करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्तं वटस्य पत्रस्य पुटे शयानां बालं मुकुन्दं मनसा स्मरामि। संहृत्य लोकान् वटपत्रमध्ये शयानमाद्यन्तविहीनरूपं सर्वेश्वरं सर्वहितावतारं बालं मुकुन्दं मनसा स्मरामि। इन्दीवरश्यामलकोमलाङ्गम् इन्द्रादिदेवार्चितपादपद्मं सन्तानकल्पद्रुममाश्रितानां बालं मुकुन्दं मनसा स्मरामि। लम्बालकं लम्बितहारयष्टिं शृङ्गारलीलाङ्कितदन्तपङ्क्तिं बिम्बादरं चारुविशालनेत्रं बालं मुकुन्दं मनसा स्मरामि। सिक्के निधायाध्या पयोदधीनि बहिर्गतायां व्रजनायिकायां भुक्त्वा यदेष्टं कपटेन सुप्तं बालं मुकुन्दं मनसा स्मरामि। कलिन्दजान्तस्थितकालयस्य फणाग्ररङ्गेन तन प्रियं तं तत्पुच्छहस्तं शरदिन्दुवक्त्रं बालं मुकुन्द मनसा स्मरामि। उलूकले बद्धमुदार शौर्यम् उत्तुङ्गयुग्मार्जुनभङ्गलीलम् उत्पुल्लपद्मायुतचारुनेत्रं बालं मुकुन्दं मनसा स्मरामि। आलोक्य मातुर्मुखमाधरेण स्तन्यं पिबन्तं सरसीरुहाक्षं सच्चिन्मयं देवमनन्तरूपं बालं मुकुन्दं मनसा स्मरामि। करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्तं वटस्य पत्रस्य पुटे शयानां बालं मुकुन्दं मनसा स्मरामि। संहृत्य लोकान् वटपत्रमध्ये शयानमाद्यन्तविहीनरूपं सर्वेश्वरं सर्वहितावतारं बालं मुकुन्दं मनसा स्मरामि। इन्दीवरश्यामलकोमलाङ्गम् इन्द्रादिदेवार्चितपादपद्मं सन्तानकल्पद्रुममाश्रितानां बालं मुकुन्दं मनसा स्मरामि। लम्बालकं लम्बितहारयष्टिं शृङ्गारलीलाङ्कितदन्तपङ्क्तिं बिम्बादरं चारुविशालनेत्रं बालं मुकुन्दं मनसा स्मरामि। सिक्के निधायाध्या पयोदधीनि बहिर्गतायां व्रजनायिकायां भुक्त्वा यदेष्टं कपटेन सुप्तं बालं मुकुन्दं मनसा स्मरामि। कलिन्दजान्तस्थितकालयस्य फणाग्ररङ्गेन तन प्रियं तं तत्पुच्छहस्तं शरदिन्दुवक्त्रं बालं मुकुन्द मनसा स्मरामि। उलूकले बद्धमुदार शौर्यम् उत्तुङ्गयुग्मार्जुनभङ्गलीलम् उत्पुल्लपद्मायुतचारुनेत्रं बालं मुकुन्दं मनसा स्मरामि। आलोक्य मातुर्मुखमाधरेण स्तन्यं पिबन्तं सरसीरुहाक्षं सच्चिन्मयं देवमनन्तरूपं बालं मुकुन्दं मनसा स्मरामि। करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्तं वटस्य पत्रस्य पुटे शयानां बालं मुकुन्दं मनसा स्मरामि। संहृत्य लोकान् वटपत्रमध्ये शयानमाद्यन्तविहीनरूपं सर्वेश्वरं सर्वहितावतारं बालं मुकुन्दं मनसा स्मरामि। इन्दीवरश्यामलकोमलाङ्गम् इन्द्रादिदेवार्चितपादपद्मं सन्तानकल्पद्रुममाश्रितानां बालं मुकुन्दं मनसा स्मरामि। लम्बालकं लम्बितहारयष्टिं शृङ्गारलीलाङ्कितदन्तपङ्क्तिं बिम्बादरं चारुविशालनेत्रं बालं मुकुन्दं मनसा स्मरामि। सिक्के निधायाध्या पयोदधीनि बहिर्गतायां व्रजनायिकायां भुक्त्वा यदेष्टं कपटेन सुप्तं बालं मुकुन्दं मनसा स्मरामि। कलिन्दजान्तस्थितकालयस्य फणाग्ररङ्गेन तन प्रियं तं तत्पुच्छहस्तं शरदिन्दुवक्त्रं बालं मुकुन्द मनसा स्मरामि।
ఉలూకలే బద్ధముదార శౌర్యం ఉత్తుంగయుగ్మార్జునభంగలీలం ఉత్పుల్ల పద్మాయుత చారునేత్రం బాలం ముకుందం మనసా స్మరామి ఆలోక్య మాతుర్ముఖమాధరేణ స్తన్యం పిబంతం సరసీరుహాక్షం సచ్చిన్మయం దేవమనంతరూపం బాలం ముకుందం మనసా స్మరామి.